श्रीगणेशाय नमः। नमामि दूतं रामस्य सुखदं चासुरद्रुहम् पीनवृत्तं महाबाहुम् सर्वशत्रुनिवारणम् नानारत्नसमायुक्तम् कुण्डलादिविराजितम् सर्वदाभीष्टदातारम् सतां वैभवमावहम् वासिनं चक्रतीर्थस्य दक्षिणस्याङ्गिरौ सदा तुङ्गाबुद्धितरङ्गस्य वातेन परिशोभितम् नानादेशगतैः सर्वैः सेव्यामननृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैः सुशक्तितः व्रजामि हनुमत्पादम् हंसकान्तिसमप्रभम् व्यासतीर्थयतीद्रेण पूजितं त्रिविधानतः त्रिवारं यः पठेन्नित्यम् स्तोत्रभक्त्या द्विजोत्तमः वाञ्छितं लभते विप्रो क्षणमासानन्तरं कलौ पुत्रार्थी लभते पुत्रान् यशार्थी लभते यशः विद्यार्थी लभते विद्याम् धनार्थी धनमाप्नुयात् सर्वथा नात्र सन्देहो हरिः साक्षी जगत्पतिः यः करात् तस्य सन्देहो स याति नरकं ध्रुवम् श्रीहनुमानस्तोत्रम् सम्पूर्णम्।